Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Atha Saptamam Dasakam, that is, birth of Hiranyagarbha. Evam Deva Chaturdashatmaka Jagat Rupena Jataha Punaha Tasyodvam Kalu Satyaloka Nilaye Jatosi Dhata Swayam Yam Samsanti Hiranyagarbham Akila Trailokya Jivatmakam Yo Bhut Svita Rajo Vikara Vikasannana Shishrusharasah. Evam Deva Chaturdashatmaka Jagat Rupena Jataha Punaha Tasyodvam Kalu Satyaloka Nilaye Jatosi Dhata Swayam Yam Samsanti Hiranyagarbham Akila Trailokya Jivatmakam Yo Bhut Svita Rajo Vikara Vikasannana Shishrusharasah. Evam Deva Chaturdashatmaka Jagat Rupena Jataha Punaha Tasyodvam Kalu Satyaloka Nilaye Jatosi Dhata Swayam Yam Samsanti Hiranyagarbham Akila Trailokya Jivatmakam Yo Bhut Svita Rajo Vikara Vikasan Nana Shishusharasah. Soyam Vishva Visargadatta Hrudayah Sampashya Manah Swayam Bodham Kalu Anavapya Vishva Vishayam Chintakulah Tastivan Tavatvam Jagatam Pate Tapatapet Evam Hi Vaihayasim Vanim Enam Asishravah Shruti Sukham Kurvan Tapaha Preranam. Soyam Vishva Visargadatta Hrudayah Sampashya Manah Swayam Bodham Kalu Anavapya Vishva Vishayam Chintakulah Tastivan Tavatvam Jagatam Pate Tapatapet Evam Hi Vaihayasim Vanim Enam Asishravah Shruti Sukham Kurvan Tapaha Preranam. Soyam Vishva Visargadatta Hrudayah Sampashyamanah Swayam Bodham Kalu Anavapya Vishva Vishayam Chintakulah Tastivan
तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीं येनम् अशिशवः श्रुतिसुकां कुर्वन्तपः प्रेरणाम् कोऽसौ माम् अवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमपि अनीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वर्षसहस्रम् आततपसा तेन त्वम् आराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठम् एकाद्भुतम् कोऽसौ माम् अवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमपि अनीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वर्षसहस्रम् आततपसा तेन त्वम् आराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठम् एकाद्भुतम् कोऽसौ माम् अवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमपि अनीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वर्षसहस्रम् आततपसा तेन त्वम् आराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठम् एकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भयो बहिः शोक क्रोध विमोह साध्वस मुखाः भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो माया यत्र कदापि नो विकुरुते भाते जगद्भयो बहिः शोक क्रोध विमोह साध्वस मुखाः भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो माया यत्र कदापि नो विकुरुते भाते जगद्भयो बहिः शोक क्रोध विमोह साध्वसमुखाः भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजाः हरि मनिष्यामावदातद्विषः नानाभूषण रत्न दीपित दिशः राजत् विमानालयाः भक्ति प्राप्त तथा विधोन्नतपदाः
दिव्यन्ति दिव्याजनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् यस्मिन्नाम चतुर्भुजाः हरिमनिष्यामावदातद्विषः नानाभूषणरत्नदीपितदिशः राजत् विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदाः दिव्यन्ति दिव्याजनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् यस्मिन्नाम चतुर्भुजाः हरिमनिष्यामावदातद्विषः नानाभूषणरत्नदीपितदिशः राजद्विमानालयाः भक्तिप्राप्त तदा विदोन्नतपदाः दिव्यन्ति दिव्याजनाः तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत् यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.